ॐ जाम्मेधान् देवगणाः पितरश्चोपासते तयामामदीयमेधया वेनां कुरुस्वाहा। नमो नमः। अयमहं डॉक्टर अखिलेश कुमार मिश्रः, वेद विभागीयः अंशकालिक सहायक प्राचार्यः, कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयः। अस्मिन् ऑनलाइन शिक्षणे भवतां समेषां स्वागतम्। अद्य मदीयः चर्च्यः विषयः श्रौतसूत्राणां परिचयः वर्तते। सुविदितम् एतत् पदजातं यत् सर्वस्यैव हि शास्त्रस्य कर्मणो वापि कस्यचित् यावत् प्रयोजनं नोक्तं तावत् तत् केन गृह्यते। एवञ्च प्रयोजनम् उद्दिश्य मन्दोऽपि न प्रवर्तते इत्यस्ति सार्वजनीनः व्यवहारः। अतः तद्व्यवहारानुगुणं व्यवहरामि। अस्यां चर्चायां भवन्तः प्रथमं श्रौतसूत्राणां का आवश्यकता इति ज्ञास्यति। द्वितीयं श्रौतसूत्रस्थ प्रतिपाद्यविषयाणां विषये ज्ञानं भविष्यति। तृतीयं श्रौतसूत्रस्य किं स्वरूपम् इति अवगमिष्यति। चतुर्थं उपलब्ध अनुपलब्ध श्रौतसूत्रग्रन्थानां विषये ज्ञानं भविष्यति। अन्तिमं च ज्ञानमिदं सम्प्राप्य श्रौतसूत्रे सामान्यतया दक्षा भविष्यति। अतः इमानि सर्वाणि उद्देश्यानि आधारीकृत्य अस्य पाठस्य विवेचनं क्रियते मया। तत्र अस्मिन् पाठे येषाम् अंशानां चर्चा भविष्यन्ति तेषां सर्वेषाम् अंशानां योजनामाध्यमेन प्रदर्शयामि। प्रथमं पाठेऽस्मिन् भवन्तः प्रथमं प्रस्तावना, अनन्तरं श्रौतसूत्रस्य स्वरूपम्, अथ च श्रौतसूत्राणां प्रतिपाद्यविषयाः, अनन्तरं श्रौतसूत्राणां नामानि, अनन्तरं सारणीमाध्यमेन चतुर्णां वेदानां सम्बन्धानां श्रौतसूत्रग्रन्थानां परिचयः, अन्ते निष्कर्षः। एतेषां समेषाम् अंशानां क्रमरूपेण विवेचनम् अधः प्रस्तूयते। तत्र आदौ प्रस्तावना। षडङ्गेषु वेदपुरुषस्य हस्तः कल्पशास्त्रम् अस्ति। अस्य हस्तस्थानात्मकस्य कल्पशास्त्रस्य महन्महत्त्वं वर्तते। अस्य कल्पनामकवेदाङ्गस्य वैशिष्ट्यं संस्कृतवाङ्मये प्रायशः दृश्यते। तद्यथा तन्त्रवार्तिके सिद्धरूपो प्रयोगो यैः कर्मणाम् अनुगम्यते ते कल्पालक्षणार्थानि सूत्राणीति प्रचक्षते। कल्पनाद्धिप्रयोगानां कल्पोनुष्ठानसाधनं
सूत्रं तु सूचना तेषां स्वयं कल्प्य प्रयोगकं कल्पाः पठितसिद्धाः हि प्रयोगानां प्रतिक्रतु। अपि च प्रसङ्गेऽस्मिन् कुमारिल् भट्टपादाः कल्पानां वैशिष्ट्यं प्रतिपादयन् कथयति। वेदादृतेऽपि कुर्वन्ते कल्पैः कर्माणि याज्ञिकाः न तु कल्पैर्विना केचिन् मन्त्रब्राह्मणमात्रकात्। अन्यत्र तु अस्य वैशिष्ट्यविषये उक्तं यत् कल्पो वेदविहितानां कर्मणाम् आनुपूर्व्येन कल्पनाशास्त्रम्। एतानि वैशिष्ट्ययुक्तानि कल्पसूत्राणि चतुर्प्रकारकाणि सन्ति। श्रौतसूत्रं, गृह्यसूत्रं, धर्मसूत्रं, शूल्बसूत्रं चेति। तत्र चतुर्विधकल्पप्रकारेषु अद्य श्रौतसूत्रनामकस्य कल्पस्य विषये चर्चा भविष्यति। अतः श्रौतसूत्रे श्रुतिप्रतिपादितानां श्रौताग्निना विधीयमानानां चतुर्दशानां यज्ञानां विवेचनं प्रस्तूयते पाठेऽस्मिन्। अथ श्रौतसूत्रस्य स्वरूपम्। प्रतिवेदं श्रौतसूत्रं पृथक् कल्पितम् इति अग्रे प्रतिपादयामि। सम्प्रति श्रौतसूत्रस्य स्वरूपविषये विचारयामि। तत्र वैदिकयज्ञस्य प्रतिपादनं श्रौतग्रन्थेन कर्तुं शक्यते। श्रौतग्रन्थानां विषयाः, विधयः, नियमाः सर्वेपि ब्राह्मणग्रन्थेभ्यः सङ्कलिताः सन्ति। प्रायेण ते विषयाः स्वशाखानुरोधेनैव विशदीकृताः। बहुत्र ब्राह्मणश्रौतसूत्रयोर्मध्ये विधिभेदोऽपि दृश्यते। तत्र श्रौतसूत्रकारो वैकल्पिकं पक्षं शाखान्तरेभ्यः प्रदर्शयति। यतो हि एकैकस्य वेदस्य नैकाः शाखाः कथिताः। ताः सर्वा अपि तत्तत् शाखाध्येतॄणां प्रमाणभूताः। मनुरपि प्रमाणयति यत् श्रुतिद्वैधं तु यत्र स्यात् तथा धर्माबुभौ स्मृतौ। अनेन ज्ञायते यत् विधिभेदे सत्यपि नास्ति कुत्रापि विसंवादः। प्रत्युत वैलक्षण्यमेव कल्पसूत्राणाम् अध्ययनेन ज्ञायते। समग्रोऽपि वेदः कर्मकाण्डायोपदिष्टः। श्रौतस्य कर्मकाण्डम् आडम्बरशून्य ज्ञानविज्ञानसहितम् आचारप्रधानं चतुर्विधपुरुषार्थसाधकं पर्यावरणस्य पोषकं समेषां चराचराणाम् उपकारकं सर्वकामदुग्धं चास्ति। सर्वत्र लोके वर्णानां कृते कश्चन भ्रमः मोहश्च अवलोक्यते। तत्रापि श्रौतविषये विशेषतः यत् ब्राह्मणादयस्त्रैवर्णिकाः क्रतौ अङ्गीकृताः, किन्तु शतपथब्राह्मणस्य अनेके प्रसङ्गाः पठ्यन्ते। यत्र खलु
प्रकारान्तरेण समस्तानां गवादिपशूनामपि श्रौतयज्ञे प्रवेशकल्पितः। किमुत मनुष्याणां यथा च आम्नातं या वै प्रजा यज्ञे अन्वा भक्ताः पराभूता वै ता एवमेवैतद्या इमाः प्रजा अपराभूतास्ता यज्ञ आभयते। मनुष्यानानुपशवो देवाननु वयांसि ओषधयो वनस्पतयो यदिदं किंचित् किंचैवमुत्सर्वं यज्ञ आभक्तम्। अनया कंडिकया सम्यक् अर्थबोधनं भवति। तस्मात् सायणाचार्यस्य भाष्यम् उपन्यस्यते यत् यजाम यज्ञानिति कीर्तने यज्ञस्य शुद्धिस्तुतया यागं तदनुप्रवेशेन प्रशंसति यावा इत्यादिना देवमनुष्यात्मकासु प्रजासु मेध्ये याः प्रजाः यष्टव्यत्वेन यज्ञम् अन्वभजन् तत्प्रकारमाहमनुख्यान्विति मनुष्यान् अनुसृत्य पशवः गवाद्याः क्षीरोधस्साधनत्वेन अनुप्रविष्टाः। देवान् अनुसृत्य वयांसि पक्षिणः अनुप्रविष्टाः। वसन्ताय कपिञ्जलाना लभते इति श्रुतेः। अथवा एकहायन प्रभृति पंचदशाहायनान्ताः पशवो वयांसि तानि अनुप्रविष्टानि इत्यर्थः। तानि अनुप्रवेशाच्चरुपुरोडासाः यूपादियज्ञसाधनद्वारेण औषधी वनस्पत्यादयः किं बहुना यत् किंच इदं प्रतीयमानं वस्तु अस्ति तत् सर्वम् अपि अयमेव द्वारिद्वारया यज्ञम् अनुप्रविष्टमेव। अतः यज्ञसंस्पर्शवत न कदाचिदपि पराभवः अस्ति। अथ श्रौतसूत्राणां प्रतिपाद्य विषयाः। श्रौताग्निसम्बन्धीनि यज्ञयागादि विधानि आवश्यकरूपेण अपेक्षितानि भवन्ति। तानि सर्वाणि आवश्यकानि यज्ञानि श्रौतसूत्रेषु सूत्ररूपेण संकलितानि सन्ति। तत्र श्रौतसूत्रेषु 14 प्रकारकाणां येषां यज्ञानां विवेचनं वर्णनं च समुपलभ्यन्ते तेषां समेषां संक्षिप्तपरिचयः अधः प्रस्तूयते। श्रौतसूत्रेषु ये 14 यज्ञाः सन्ति तेषु 7 हविर्यज्ञाः 7 सोमयज्ञाश्च। तत्र हविर्यज्ञे अग्न्याधानः अग्निहोत्रः दर्शपौर्णमासः आग्रहायणः चातुर्मास्यः निरूढपशुबन्धः सौत्रामनिश्चेति इमे 7 संख्यकाः हविर्यज्ञाः सन्ति। सोमयज्ञे अग्निष्टोमः अत्यग्निष्टोमः उक्थः षोडशी वाजपेयः अतिरात्रः आप्तो यामश्चेति 7 संख्यकाः इमे अपि सोमयज्ञाः सन्ति। इमे 7 हविर्यज्ञाः 7 सोमयज्ञाः आहत्य
चतुर्दशसङ्ख्यकाः यज्ञाः प्रधानतया श्रौतसूत्रेषु प्रतिपादिताः सन्ति। एतेषां यज्ञानां समारम्भे यानि तत्त्वानि आवश्यकानि भवन्ति तानि संक्षेपेण अधः प्रस्तूयते। तत्र हविर्यज्ञेषु घृतं, पायसं, दधि, पुरोडाशादिकानां हविष्यान्नानाम् आहुतयः प्रदीयन्ते। हविर्यज्ञेषु अग्निहोत्रं प्रमुखम् अस्ति। अस्मिन् यज्ञे त्रेताग्नौ द्वे द्वे आहुति प्रदीयते। दर्शपौर्णमासः अमावास्यातः पूर्णिमापर्यन्तं क्रियते। चातुर्मास्यः मासचतुष्टयपर्यन्तं भवति। निरूढपशुबन्धः यज्ञः प्रतिवर्षं वर्षाऋतौ मकरकर्कसङ्क्रान्तौ वा विधीयते। सौत्रामणिः इन्द्रार्थं क्रियमाणः पशुयागः वर्तते। सोमयज्ञेषु प्रमुखः अग्निष्टोमयज्ञोऽस्ति। अयं षोडशऋत्विजात्मकः एकः यज्ञोऽस्ति। अस्मिन् यज्ञे सोमरसं निष्पाद्य हविर्दीयते। श्रौतयागः कस्यचित् व्यक्तिविशेषस्य कृते क्रियते। इयमेव अस्य विशेषता अस्ति। एकाः साध्ये यागे प्रातर्मध्याह्ने सायञ्चेति त्रीणि सवनानि कर्तव्यत्वेन उद्दिष्टानि। सोमयागेषु अग्निचयनाख्यो पवित्रतमः विधिः अस्ति इति। अतः परं श्रौतसूत्रग्रन्थानां नामानि। तत्र सम्प्रति 15 श्रौतसूत्रग्रन्थाः उपलभ्यन्ते। तद्यथा आश्वलायन श्रौतसूत्रं, सांख्यायन श्रौतसूत्रं, कात्यायन श्रौतसूत्रं, बौद्धायन श्रौतसूत्रं, आपस्तम्भ श्रौतसूत्रं, हिरण्यकेशि श्रौतसूत्रं, वासत्याषाढ श्रौतसूत्रं, वैखानस श्रौतसूत्रं, भारद्वाज श्रौतसूत्रं, मानव श्रौतसूत्रं, आर्षेय श्रौतसूत्रं, लाट्यायन श्रौतसूत्रं, द्राह्यायन श्रौतसूत्रं, जैमिनीय श्रौतसूत्रं, वैतायन श्रौतसूत्रं चेति। अतः परं सारणीमाध्यमेन चतुर्णां वेदानां श्रौतग्रन्थानां क्रमरूपेण प्रदर्शनं। तत्र प्रथमं ऋग्वेदीयश्रौतसूत्रम्। ऋग्वेदस्य श्रौतसूत्रद्वयम् अस्ति। प्रथमम् आश्वलायन श्रौतसूत्रं, द्वितीयं सांख्यायन श्रौतसूत्रम्। अथ शुक्लयजुर्वेदीय श्रौतसूत्रम्। अस्य वेदस्य एकैव श्रौतसूत्रम् अस्ति, कात्यायन श्रौतसूत्रम्। अथ कृष्णयजुर्वेदीय श्रौतसूत्रम्, बौद्धायन श्रौतसूत्रम्, आपस्तम्भ श्रौतसूत्रम्, हिरण्यकेशि श्रौतसूत्रम्, वासत्याषाढ श्रौतसूत्रम्, वैखानस श्रौतसूत्रम्, भारद्वाज श्रौतसूत्रम्, मानव श्रौतसूत्रम्। इमे षड्श्रौतसूत्रग्रन्थाः कृष्णयजुर्वेदस्य उपलभ्यन्ते सम्प्रति। सामवेदीय श्रौतसूत्रम्। सामवेदसम्बद्धानि 4 श्रौतसूत्राणि सन्ति। तद्यथा
आर्षेयश्रौतसूत्रं लाट्यायनश्रौतसूत्रं द्राह्यायनश्रौतसूत्रं जैमिनीयश्रौतसूत्रं चेति। अथ अथर्ववेदीयश्रौतसूत्रम्। अथर्ववेदस्य एकमेव श्रौतसूत्रम् उपलभ्यते, वैतायनश्रौतसूत्रम्। अद्यतनीये पाठे भवन्तः चतुर्विधकल्पभेदेषु श्रौतसूत्रकल्पानां विषये सामान्यज्ञानं प्राप्नुवन्तः। तत्र वेदानां द्वितीयम् अङ्गम् अस्ति कल्पः। तस्य किं वैशिष्ट्यं? स च कल्पः चतुर्षु भागेषु विभक्तः। तत्र प्रथमं श्रौतसूत्रमस्ति। तत्रापि श्रौतसूत्रे प्रधानतया श्रुतिप्रतिपादितचतुर्दशयागानां विवेचनं, श्रौतसूत्रस्य स्वरूपं, श्रौतसूत्रे प्रतिपाद्यविषयाः, श्रौतसूत्राणां नामानि इत्यादि विषयाणां चर्चाः अस्मिन् शिक्षणे भवन्तः पठितवन्तः। अनेन स्पष्टं भवति यत् श्रौतसूत्रं विना वैदिकयागं वा वैदिकयज्ञानां पूर्णज्ञानं कदापि न सम्भविष्यति। अतः निष्कर्षरूपेण वच्मि यत् वेदमन्त्राणां सम्यक् विवेचनं, यज्ञानां विषये ज्ञानञ्च श्रौतसूत्राणाम् अभावे न हि कर्तुं शक्यते। अतः नूनमेव सर्वविधप्रयत्नेन एषां श्रौतसूत्राणाम् अध्ययनाध्यापनं कर्तव्यम् इति